हरिः ओम् जलेन शीतलीकरणम् पुष्पैदेवाभिवन्दनम् कर्पूरनिराञ्जनं समर्पयामि। श्रीगङ्गादेव्यै नमः। हस्ते अक्षतपुष्पाणि गृहीत्वा मन्त्रपुष्पाञ्जलिः। हरिः ओम् यज्ञेन यज्ञमय जन्तु देवास्थानि धर्माणि प्रथमान्या सन्नाते हराकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो शक्तिः प्रचोदयात्। हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरिः ओम् महानन्दायै च विद्महे मोक्षदायिन्यै च धीमहि तन्नो गङ्गे प्रचोदयात्। सेवन्ति कावकुलजं पटपाटलाजे पुन्नागजादिकरवेलरसालपुष्पै बिल्वप्रवाल तुलसीदलमञ्जरीभिः त्वां पूजयाम जगदीश्वरि मे प्रसीदो। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तो ग्रहाण परमेश्वरी। श्रीगङ्गादेव्यै नमः। चरणकमलयोः मन्त्रपुष्पाञ्जलिं समर्पयामि। बोलिए श्री महानदी मैया की जय। बोलिए श्री गंगा मैया की जय। बोलिए श्री मातु गंगे